So when we are learning the Ekavachanam, Bahuvachanam, we said we have the Linga Bedam up to Chatvari, right? So let us learn that one today. Ekaha Chashakaha. Ekaha Chashakaha. Dvau Chashakau. Dvau Chashakau. Trayaha Chashakaha. Trayaha Chashakaha. Chatvaraha Chashakaha. Chatvaraha Chashakaha. Then from here sing. Pancha Chashakaha. Shat Chashakaha. Sapta Chashakaha. एकवारं पुनः एकः चषकः एकः चषकः द्वौ चषकौ द्वौ चषकौ एकः चषकः द्वौ चषकौ त्रयः चषकाः त्रयः चषकाः चत्वारः चषकाः पञ्च चषकाः सप्त चषकाः continues further to चत्वारि एकः चषकः द्वौ चषकौ त्रयः त्रयः चषकाः चत्वारः चषकाः पञ्च चषकाः. So if you want to say in the pair, चषकद्वयं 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 चमसः एकः चमसः द्वौ चमसौ द्वौ चमसौ त्रयः चमसाः त्रयः चमसाः चत्वारः चमसाः पञ्च चमसाः. Want to say the pair? चमसद्वयं चमसद्वयं और द्वौ चमसौ द्वौ चमसौ और चमसद्वयं. We go to the Strilinga pada. स्थालिका स्थालिका एका स्थालिका एका स्थालिका स्थालिका द्वयं स्थालिका द्वयं द्वे स्थालिके द्वे स्थालिके स्थालिका द्वयं द्वे स्थालिके तिस्रः स्थालिकाः तिस्रः स्थालिकाः तिस्रः स्थालिकाः चतस्रः स्थालिकाः चतस्रः स्थालिकाः. And from here continue. पञ्च स्थालिकाः पञ्च स्थालिकाः एका स्थालिका एका स्थालिका स्थालिका द्वयं स्थालिका द्वयं द्वे स्थालिके द्वे स्थालिके तिस्रः स्थालिकाः तिस्रः स्थालिकाः चतस्रः स्थालिकाः
चतस्रः स्थालिकाः पञ्च स्थालिकाः पञ्च स्थालिकाः कुञ्चिका कुञ्चिका एका कुञ्चिका एका कुञ्चिका कुञ्चिका द्वयं कुञ्चिका द्वयं द्वे कुञ्चिके द्वे कुञ्चिके तिस्रः कुञ्चिकाः तिस्रः कुञ्चिकाः चतस्रः कुञ्चिकाः चतस्रः कुञ्चिकाः पञ्च कुञ्चिकाः पञ्च कुञ्चिकाः ईकारान्त स्त्रीलिङ्ग अङ्कनी अङ्कनी एका अङ्कनी एका अङ्कनी अङ्कनी द्वयं अङ्कनी द्वयं द्वे अङ्कन्यौ द्वे अङ्कन्यौ तिस्रः अङ्कन्यः तिस्रः अङ्कन्यः चतस्रः अङ्कन्यः चतस्रः अङ्कन्यः पञ्च अङ्कन्यः पञ्च अङ्कन्यः अङ्कनी एका अङ्कनी द्वे अङ्कन्यौ द्वे अङ्कन्यौ तिस्रः अङ्कन्यः तिस्रः अङ्कन्यः चतस्रः अङ्कन्यः चतस्रः अङ्कन्यः पञ्च अङ्कन्यः पञ्च अङ्कन्यः Now let's go to them. नपुंसकलिङ्ग फलं फलम् एकं फलम् एकं फलं फलद्वयं फलद्वयं द्वे फले द्वे फले त्रीणि फलानि त्रीणि फलानि चत्वारि फलानि चत्वारि फलानि पञ्च फलानि पञ्च फलानि पुष्पम् एकं पुष्पम् एकं पुष्पं पुष्पद्वयं पुष्पद्वयं द्वे पुष्पे द्वे पुष्पे त्रीणि पुष्पाणि त्रीणि पुष्पाणि चत्वारि पुष्पाणि चत्वारि पुष्पाणि पञ्च पुष्पाणि पञ्च पुष्पाणि नमस्ते नमस्ते शुभोदयं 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 महोदय सूर्ये मम नाम किम् भवतः नाम रघुः भवत्याः नाम किम् मम नाम सूर्यकुमारी एतत् किम् एतत् एतत् किम् एतत् पुस्तकं कति पुस्तकानि सन्ति द्वे पुस्तकानि सन्ति द्वे पुस्तकानि द्वे पुस्तके सन्ति द्वे पुस्तके कति पुस्तकानि सन्ति
द्वे पुस्तके सन्ति। द्वे पुस्तके अत्र बहुवचने सन्ति। वयम् अस्धातोः रूपाणि ज्ञातवन्तः किल? अस्ति, स्तः, सन्ति. You remember? We learned asdhatoh rupani. Now it is time to use them, to use our knowledge. Pustakam asti. Pustakam asti. Pustake staha. Surya. Kati pustakani santi? त्रीणि पुस्तकानि सन्ति। त्रीणि पुस्तकानि सन्ति. कति पुस्तकानि सन्ति? एकं पुस्तकम्। See, when I ask the question, I have to use kati santi. How many are there? But while answering, since you're asking specifically, you are saying, ekam pustakam asti. एषः कः? एषः स्यूतः। कति स्यूताः सन्ति? त्रयः स्यूताः सन्ति। त्रयः स्यूताः सन्ति. कति स्यूताः सन्ति? द्वौ स्यूतौ स्तः। कति स्यूताः सन्ति? द्वौ स्यूतौ स्तः। कति स्यूताः सन्ति? एकः स्यूतः अस्ति। एकः स्यूतः अस्ति. द्वौ स्यूतौ स्तः. त्रयः स्यूताः सन्ति. एषा का? एषा दूरवाणी। कति दूरवाण्यः सन्ति? तिस्रः दूरवाण्यः सन्ति। तिस्रः दूरवाण्यः सन्ति. त्रीणि दूरवाण्यः न, तिस्रः दूरवाण्यः सन्ति. कति दूरवाण्यः सन्ति? एका दूरवाणी अस्ति. एका दूरवाणी अस्ति. कति दूरवाण्यः सन्ति? द्वे दूरवाण्यौ स्तः। कति दूरवाण्यः सन्ति? द्वे दूरवाण्यौ स्तः। कति दूरवाण्यः सन्ति? तिस्रः सन्ति। तिस्रः दूरवाण्यः सन्ति. तिस्रः. द्वे दूरवाण्यौ स्तः. एका दूरवाणी अस्ति. एकं पुस्तकम् अस्ति. द्वे पुस्तके स्तः. त्रीणि पुस्तकानि सन्ति. एकः स्यूतः अस्ति. द्वौ स्यूतौ स्तः. त्रयः स्यूताः सन्ति. So we already learned asti, stah, santi. We already learned syutah, syutau, syutah. Nadi, nadyau, nadyah. Duravani, duravanyau, duravanyah. Pustakam, pustake, pustakani. We also learned asti, stah, santi. Today, we learned the Sankhya forms, number forms in 3 genders. You already learned up to number 4.
there is a linga bheda. Chatvari paryantam sankhyanam linga bhedah bhavati. Pancha arabhya sankhyanam linga bhedah nasti. So there is a difference in gender for the numbers in Sanskritam up to 4. The numbers you learn, ekam, dve, trini, chatvari, that's how you learn, right? Those numbers are neutral, neuter gender forms, right? So in the 3 lingas, the 4 numbers are ekaha punlinge, eka strilinge, ekam napumsakalinge, dvau punlinge, द्वे स्त्रीलिंगे, द्वे नपुंसकलिंगे, त्रयः पुल्लिंगे, तिस्रः स्त्रीलिंगे, त्रीणि नपुंसकलिंगे, चत्वारः पुल्लिंगे, चतस्रः स्त्रीलिंगे, चत्वारि नपुंसकलिंगे. पंच आरभ्य रूपाणि समानानि. पंच पंच पंच, षट् षट् षट्, they are the same. How do you remember these forms? You're learning so many new words. With examples. Always remember with example. Ekaha, ekaha balakaha. Ekaha. Don't try to remember ekaha, pullinga rupam, or in English, oh, in masculine gender, eka. No. Remember by usage. Ekaha balakaha. Ekaha balakaha. That's why I do the exercise. Ekaha balakaha. Eka balika, eka balika, eka balika, eka balika. So if you remember eka balika, you'll remember eka automatically. Ekam pustakam, ekam pustakam. Dvau balakau, dve balike, dve pustake. Trayah balakaha, tisrah balikaha, त्रीणि पुस्तकानि. चत्वारः बालकाः, चतस्रः बालिकाः, चत्वारि पुस्तकानि. पंच बालकाः, पंच बालिकाः, पंच पुस्तकानि. षड् बालकाः, षट् बालिकाः, षट् पुस्तकानि. So from pancha onwards, there is no linga bheda. We learned that. Surya, agachatu. इदानीं पुनः एकम् अभ्यासं कुर्मः. इदानीं प्रश्नाः केवलम् अत्र संख्यानां प्रयोगः केवलं पाठे भवति इति न, व्यवहारे अपि. सूर्य आगच्छतु. भवत्याः नाम किम्? मम नाम भवत्याः पुत्रस्य नाम किम्? पुत्रस्य नाम रोहनः. कनिष्ठः. ज्येष्ठपुत्रस्य नाम किम्? मम पुत्रस्य नाम रोहितः. रोहितः. भवत्याः कति पुत्राः सन्ति? मम द्वौ पुत्रौ सन्ति. स्तः. भवत्याः कति पुत्राः सन्ति? मम द्वौ. मां पृच्छन्तु. भवतः कति पुत्राः सन्ति? मम अपि द्वौ पुत्रौ स्तः. मम द्वौ पुत्रौ स्तः. भवत्याः कति पुत्रिकाः सन्ति? मम एका. भवतः कति? भवतः पिता सन्ति? मम एका पुत्रिका अस्ति. See this in conversation. एकः पुत्रः, द्वौ पुत्रौ,
त्रयः पुत्राः, एका पुत्रिका, एका पुत्री, द्वे पुत्रिके, द्वे पुत्र्यौ, तिस्रः पुत्रिकाः, तिस्रः पुत्र्यः. But after that you may not need the numbers, because nowadays even dvau putra is too much, 2 sons is too much, 2 daughters is too much, right? So we are all content with ekah putraha or eka putrika, right? Both. So I repeat, in summary, what have we learned today? In Sanskritam, numbers 5 onwards, pancha arabhya, संख्यानां लिंगभेदः न भवति संस्कृतभाषायां. 4 पर्यन्तम् एकमारभ्य लिंगभेदः भवति. So there is a lingabheda starting from 1 up to 4. 5 onwards there is no lingabheda. Astu.